न बहुव्रीहौ इत्यत्र न्यासकारेण यद्व्याख्यातम् एवं न्यासकारपङ्क्तिम् उद्धृत्य प्रक्रियाकौमुदीकारेण एवं प्रसादकारेण च यद्व्याख्यातं तत्सर्वं प्रामादिकम् इति निरूपितं प्रातः। एकार्थी भावः समासे स्वीक्रियते इति खलु उक्तं। तस्मात् वैयाकरणैः एकार्थी भावः स्वीकृतः, एकः पदार्थः भवति। तस्मात् उत्तरपदे लक्षणा इत्यादि वक्तुं न शक्यते। यदि उत्तरपदे लक्षणां स्वीकृत्य तेन पूर्वपदार्थः स्वार्थोपस्थापकः इत्यादि उक्तं खलु, तदपि निराकृतं। तस्य द्वेधा विकल्पः प्रदर्शितः। सः सर्वथा निरर्थको वा अथवा स्वार्थोपस्थापको वा। निरर्थकश्चेत् स्वार्थोपस्थापकत्वं नास्ति, सर्वार्थबोधकत्वं नास्ति। यदि स्वार्थोपस्थापकः तर्हि विशेषणान्वयापत्तिः। सुन्दरादि पदवत् राजपुरुष इत्यादि तद्वदत्र अन्वयापत्तिः, अतः दोषः। वैयाकरणैः एकार्थी भावम् अङ्गीकुर्वद्भिः तथा वक्तुम् अशक्यत्वाच्च इत्येवं न्यासकार्यमतं निराकृतम्। अग्रे यदपि व्याचक्षुः, ते एव प्रक्रियाकौमुदीकाराः तद्व्याख्यातारश्च प्राचीनाः। यदपि व्याचक्षुः त्वं पिता यस्य इत्यादौ विग्रहवाक्ये प्राप्ता संज्ञा निषिध्यते इति। तदपि न। विग्रहवाक्यं हि लौकिकम् अलौकिकं वा विवक्षितम्। एवं पङ्क्तिः या लिखिता अस्ति तैः तदपि सम्यक् नास्ति इति। कुतः? त्वं पिता यस्य इति विग्रहवाक्ये प्राप्ता संज्ञा निषिध्यते इति। त्वं पिता यस्य इति खलु न्यासकारेण स्वीकृतं, विग्रहः प्रदर्शितः। तस्मिन् विग्रहवाक्ये या प्राप्ता संज्ञा सा निषिध्यते। विग्रहवाक्ये इत्युक्ते विग्रहवाक्यं लौकिकं वा अलौकिकं विवक्षितं नाद्यः। लौकिकविग्रहवाक्यं न। कुतः? प्रक्रियावाक्ये एव अयं निषेधः। तत्कपितृकः इत्यादौ अलौकिकप्रक्रियावाक्यं विग्रहवाक्यं यदस्ति तत्र खलु निषेधः। संज्ञायां प्राप्तायां तत्र निषेधः सार्थकः इति उक्तम्। अतः लौकिकविग्रहवाक्ये इति न। त्वं पिता यस्य इति विग्रहवाक्ये इत्युक्तं। तेन लौकिकविग्रहवाक्यं स्वीकर्तुं न शक्यम्। प्रक्रियावाक्ये अयं निषेधः, न तु लौकिके इति कैयटग्रन्थविरोधः। कैयटः प्रमाणं। कैयटः कः? कैयटः श्रुतः महाभाष्यस्य टीकाकारः। प्रदीपव्याख्यानं रचितवान् कैयटः, कैयटोपाध्यायः। तेन उक्तं प्रक्रियावाक्ये निषेधः प्रवर्तते इति। अतः तद्विरोधो भवति लौकिकविग्रहवाक्यं स्वीक्रियते चेत्। प्रकृतसन्दर्भगत पूर्वापर स्वग्रन्थविरोधाच्च एतैः प्रक्रियाकौमुदीकारैः न्यासकारैर्वा अलौकिकप्रक्रियावाक्यमेव स्वीकृतं। तत्रैव संज्ञामाशङ्क्य बहुव्रीहौ चिकीर्षिते इत्यादि अध्याहारः तत्रैव उक्तः। एवञ्च एतत् प्रकरणे अलौकिकप्रक्रियावाक्यम् उपादाय संज्ञा प्रवर्तते वा न वा इति विचारः कृतः खलु, तद्विरोधो भवति, प्रकरणविरोधो भवति यदि लौकिकविग्रहवाक्यं स्वीक्रियते। तर्हि अलौकिकविग्रहवाक्यं स्वीक्रियते इति कथयामः। त्वं पिता यस्य इति विग्रहवाक्ये प्राप्ता संज्ञा निषिध्यते इत्यत्र विग्रहवाक्यमित्यनेन अलौकिकप्रक्रियावाक्यं स्वीकुर्मः चेत् उक्तं त्वं पिता यस्य इति अलौकिकविग्रहवाक्यं वा न। अतः एतत् पङ्क्तिः सम्यक् नास्ति, विरोधोऽस्ति।
त्वं पिता यस्य इत्यादौ विग्रहवाक्ये प्राप्ता संज्ञा निषिध्यते इति तदपि न। विग्रहवाक्यं हि लौकिकम् अलौकिकं वा विवक्षितं नाद्यः। लौकिकं न, प्रक्रियावाक्ये अयं निषेधः न तु लौकिके इति कैयटग्रन्थविरोधात्। प्रकृतसन्दर्भगत पूर्वापरस्वग्रन्थविरोधाच्च स्वयं तैः प्रक्रियावाक्ये एव निषेधः इति उक्तत्वात् न द्वितीयः। तस्य युष्मत्सु पितृसु इत्याकारकत्वेन त्वं पिता यस्य इत्याकारकत्वाभावात्। कस्य? अलौकिकस्य। तस्मात् प्राचीनैः यः पङ्क्तिः लिखिता सा न युक्ता। यदपि व्याचक्षुः ननु अतिसर्वादौ तेन किम् उक्तं? त्वं पिता यस्य इति विग्रहवाक्ये सर्वनामसंज्ञा प्राप्ता सा निषिध्यते न बहुव्रीहौ इत्यनेन। विग्रहवाक्यं कीदृशं? त्वं लौकिकं वा अलौकिकं वा इति खलु पृष्टम्। इदं त्वया उदाहृतं यद्वाक्यमस्ति तद् लौकिकं, तत्र संज्ञा निषिध्यते वा? प्रक्रियावाक्ये इति कैयटेन उक्तं। तर्हि प्रक्रियावाक्यमेव मया विवक्षितं चेत् कीदृशं प्रदर्शितं वाक्यं? त्वं पिता यस्य, तत् प्रक्रियावाक्यं वा? अलौकिकं खलु तत्, लौकिकं वाक्यं तत्, अलौकिकं न। तस्मात् सर्वथा विरोधः इति। प्रक्रियावाक्यं चेत् युष्मत्सु पितृसु इत्येव प्रक्रियावाक्यं, त्वं पिता यस्य इति न। अस्तु, अग्रे गच्छामः। यदपि व्याचक्षुः ननु अतिसर्वादौ संज्ञा न प्रवर्तते, त्वत्कपितृकादौ तु संज्ञा प्रवर्तते इत्यत्र किं मानम्? तेन पूर्वमुक्तं खलु न्यासकारैः अतिसर्वाय प्रियविश्वाय इत्यादौ स्मायाद्यादेशप्रसङ्गो नास्ति इति खलु। तत्र समुदायस्य संज्ञा निषेधः, अवयवस्य न। अवयवस्य नास्ति चेदपि तत्र स्मायाद्यादेशप्रसङ्गो नास्ति। कुतः? अङ्गसंज्ञा अपेक्षते इति खलु उक्तं स्मायाद्यादेशविधौ। तस्माद् विशिष्टस्य अङ्गत्वं वर्तते, विशिष्टस्य सर्वनामता नास्ति। अवयवस्य सर्वनामता अस्ति, तस्य अङ्गसंज्ञा नास्ति। तस्मात् तत्र निषेधस्य उपयोगो नास्ति इति उक्तम्। किन्तु त्वत्कपितृकः इत्यादौ अवयवस्य सर्वनामसंज्ञा प्राप्ता सा निषेधव्या इति उक्तम्। तर्हि इदानीम् अवयवे सर्वनाम अतिसर्व इत्यत्र पूर्वम् इदमपि उक्तम्, अतिसर्वाय इत्यत्रापि निषेधापत्तिः इति। अतिसर्वाय इत्यत्रापि सर्वनामसंज्ञापत्तिः। अवयवस्य सर्वनामसंज्ञा अस्ति खलु, तदन्तविधिना इदानीं विशिष्टस्यापि स्यात् इति खलु आपादितम्। अतिसर्वाय इत्यत्र न भवति, त्वत्कपितृकः इत्यत्र भवति संज्ञा, तदत्र निषिध्यते इति उक्तं। अतः आगतः सः विषयः। त्वत्कपितृकः न तत्र तु किं कार्यं विधीयते? सर्वनामसंज्ञायां सत्यां तन्निमित्तकं किं कार्यम्? अकच् प्रत्ययः खलु। अकच् प्रत्ययः अङ्गाधिकारे नास्ति, तदन्तविधिना न। त्वत्कपितृकः इत्यत्र युष्मत्सु पितृसु इत्यत्र बहुव्रीहिसमासे सति अवयवे सर्वनामता अस्ति इति तस्य आशयः। समुदाये नास्ति चेदपि अवयवे सर्वनामसंज्ञा अस्ति। युष्मत् इति अवयवः खलु, तस्य सर्वनामता अस्ति, अतः अकच् प्रत्ययः प्राप्नोति। अतः निषेधार्थं सूत्रम् आवश्यकम् इति तेन उपपादितम्। अतिसर्वाय इत्यत्रापि अवयवस्य अस्ति चेत् समुदायस्यापि तदन्तविधिना प्राप्नोति इति आक्षेपः कृतः। तत्र अतिसर्व इत्यत्र न भवति, त्वत्कपितृकः इत्यत्र भवति अवयवस्य इति उक्तं। तत्र किं मानम् इति पृच्छ्यते इदानीं। तत्र व्याख्यानं क्रियते यतैः।
ननु अतिसर्वादौ संज्ञा न प्रवर्तते त्वत्कपितृपादौ तु संज्ञा प्रवर्तते सर्वनामसंज्ञा इत्यत्र किं विनिगमकं तत्र अनङ्गकार्यत्वेन इति अङ्गकार्यत्वेन स्मायाद्यादेशो न भवति इति न्यासकारेण व्याख्यातम् न्यासकारस्य तां पङ्क्तिम् आदाय अनङ्गकार्य पूर्वम् अनेन व्याख्यातं खलु अनङ्गकार्यत्वेन अगत्स्यादिति अनङ्गकार्यत्वेन इत्यस्य किं व्याख्यानम् इति चेत् अङ्गशब्दः समुदायपरः अङ्गशब्दः समुदायपरः समुदायं बोधयति तेन अतिसर्व इत्यत्र अङ्गस्य संज्ञा अपेक्षिता सर्वनाम्नः अङ्गात् स्मायादि विधानात् अवयवमात्रस्य सत्यपि सर्वनामत्वे दोषाभावात् इति उच्यते अङ्गस्य सर्वनामसंज्ञा अपेक्षिता अङ्गं नाम समुदायः समुदायस्य सर्वनामसंज्ञा अपेक्षिता समुदायस्य तु नास्ति समुदायश्च विशेषे वर्तते इति खलु उक्तं तेन विशिष्टार्थम् अन्यपदार्थं बोधयति समुदायः अवयवस्य तु सर्वनामसंज्ञा अस्ति एवञ्च स्मायादिप्रवृत्त्यर्थम् अङ्गस्य अर्थात् समुदायस्य संज्ञा अपेक्षिता सर्वनामसंज्ञा अपेक्षिता तन्नास्ति एवं खलु अकचि प्रत्ययस्य प्रवृत्त्यर्थं समुदायः नापेक्षितः अवयवस्य तु सर्वनामसंज्ञा अस्ति तस्मात् अकचि प्राप्नोति सूत्रम् आरभ्यते एवञ्च अङ्गशब्दस्य अङ्गसंज्ञापरत्वं न अङ्गमिति समुदायपरत्वम् आश्रित्य उच्यते अङ्गशब्दः समुदायपरः तेन अतिसर्व इत्यत्र अङ्गस्य संज्ञा अपेक्षिता अङ्गस्य नाम समुदायस्य सर्वनामसंज्ञा अपेक्षिता सर्वनाम्नः अङ्गा यद् अङ्गं सर्वनाम भवति तस्मात् परस्य ङेः स्मै स्यात् इत्यर्थः सर्वनाम्नः अङ्गात् स्मायादिविधानात् अवयवमात्रस्य सत्यपि सर्वनामत्वे केवलस्य अवयवस्य सर्वनामत्वे सत्यपि दोषो नास्ति अवगम्यते वा अतिसर्वा इत्यत्र दोषो वार्यते इति अतिसर्व इत्यस्य सर्वनामसंज्ञा अपेक्षिता तन्नास्ति अङ्गस्य अपेक्षा इति खलु अङ्गस्य अपेक्षितत्वेन इत्युक्तम् अङ्गस्य नाम अङ्गस्य समुदायस्य सर्वनामसंज्ञायाः अपेक्षितत्वेन सामानाधिकरण्येन अत्र अर्थः अङ्गात् सर्वनाम्नः अङ्गात् परस्य ङेः स्मै आदेशः अङ्गसंज्ञा कस्य वर्तते अतिसर्व इत्यस्य वर्तते खलु यस्य सर्वनामसंज्ञा वर्तते तस्यैव अङ्गसंज्ञा अपेक्षिता यस्य अङ्गस्य समुदायस्य सर्वनामसंज्ञा यस्मात् अङ्गात् समुदायात् ङे प्रत्ययः विहितः अस्ति तस्यैव सर्वनामसंज्ञा अपेक्षिता अतिसर्व इत्यस्मात् खलु विहितः अस्ति ङे प्रत्ययः अतः तस्यैव अङ्गत्वं वर्तते तत् समुदायस्यैव किम् अपेक्षते सर्वनामसंज्ञा अपेक्षते तत्तु नास्ति समुदायस्य अतः तत्र अवयवस्य सर्वनामसंज्ञा अस्ति चेदपि तस्य अङ्गत्वाभावः समुदायत्वाभावात् समुदायस्य सर्वनामसंज्ञाभावात् स्मायादेशो न भवति किमिति तत्र तु अङ्गशब्दः अङ्गसंज्ञापर एव तत्र न अङ्गाधिकारे तत्र वर्तते न्यासकारेण उक्तं यद्वाक्यं तत्र अङ्गशब्दः समुदायपरः इति समुदायो हि विशेषे वर्तते इति खलु तेन उक्तम् अतः अनङ्गत्वेन अकत्स्यात् इति एकं वाक्यमुक्तं खलु अङ्गं नाम इदानीं समुदायः इति समुदायस्य संज्ञा अपेक्षिता स्मायादेशविधौ अतः तत्र अवयवस्य संज्ञा अस्ति चेदपि समुदायस्य सर्वनामसंज्ञा नास्ति इत्यतः स्मायादेशो न भवति अतिसर्वा इत्यत्र दोषो नास्ति किमिति सर्व इत्यस्य भवति चेत् तद् अस्मदीयम् उत्तरं तद् सिद्धान्तिनः उत्तरं तद् इदानीं तैः यद्व्याख्यातं तदाश्रित्य उच्यते तदुपरि उत्तरं न तदुपरि
तैः ये ये पक्षाः व्याख्याताः ते सर्वेपि पक्षाः खण्डनार्थम् अत्र स्वीकृताः। अतिसर्व इत्यत्र के वा अकचि वा को भेदः? न कोऽपि भेदः। के वा अकचि वा न कोऽपि भेदः तत्र अतिसर्वः इत्यत्र अस्ति वा? अवयवस्य सर्वनामसंज्ञा अस्ति यत् प्राप्नोति, रूपे भेदो नास्ति, अतः विचारो न कृतः। तेन अतिसर्व इत्यत्र अङ्गस्य संज्ञा अपेक्षिता, सर्वनाम्नः अङ्गात् स्मायादिविधानात् अवयवमात्रस्य सत्यपि सर्वनामत्वे दोषाभावात्। समुदाये च समुदायस्य संज्ञा नास्ति। कुतः? समुदाये च समुदायार्थं प्रति सर्वादेः उपसर्जनत्वात्, समुदायार्थं प्रति सर्वादेः उपसर्जनत्वात् तदन्तस्य संज्ञा न भवति इति उक्तम्। एतत् सर्वं विरुद्धमेव अत्यन्तं। समुदायार्थं प्रति सर्वादीनाम् अवयवानां विशेषणत्वेन उपसर्जनत्वेन तेषाम् अतः तदन्तविधिनापि सर्वनामसंज्ञा न भवति, तदपि स्वीक्रियते देहे, असम्बद्धं व्याख्यायते। समुदाये च समुदायार्थं प्रति सर्वादेः उपसर्जनत्वात् भवदुक्तरीत्या सिद्धान्तिना उच्यते खलु, तदन्तविधिना प्राप्नोति इति आक्षिप्यते, तदन्तविधिनापि न भवति, समुदायार्थं प्रति तस्य उपसर्जनत्वात्। सर्वशब्दस्य तदन्तविधिनापि न भवति इति अतिसर्वाय इत्यत्र रक्षणं क्रियते। अतिसर्वाय इत्यत्र दोषः न भवेत् इत्येतदर्थं व्याख्यायते। एतावदापि त्वत्कपितृकः इत्यत्र युष्मच्छब्दस्य सर्वनामसंज्ञा अस्ति, अतिसर्वाय इत्यत्र सर्वनामसंज्ञा नास्ति अवयवस्य इति प्रतिपादितं भवति। तदेव समर्थयन् अस्ति सः। पूर्वम् उपक्रान्तं खलु, किं विनिगमकम्? अतिसर्वाय इत्यत्र सर्वनामसंज्ञा नास्ति, त्वत्कपितृकः इत्यत्र सर्वनामसंज्ञा प्राप्नोति इत्यत्र किं विनिगमकम्? इदमेव विनिगमकम्। परन्तु इदं युक्तिसहं न, निराक्रियते। समुदाये च समुदायार्थं प्रति सर्वादेः उपसर्जनत्वात् तदन्तस्य संज्ञा न भवति इति युक्तं। किमिति? अतिसर्व सर्वमतिक्रान्तः अतिसर्वः इति खलु अस्ति। अतिसर्व इति समुदायस्य यः अर्थः अस्ति, अतिक्रान्तार्थः, तस्य तमर्थं प्रति अवयवानाम् उपसर्जनत्वं खलु विशेषणत्वं वर्तते। समुदायार्थं प्रति अवयवस्य विशेषणत्वात् तस्य उपसर्जनत्वमस्ति, तस्मात् सर्वनामसंज्ञा नास्ति, तदन्तविधिनापि नास्ति। नास्ति नास्ति इत्येव उच्यते। सत्यं व्याख्यानान्तरम् इदानीं तदपि खण्डनीयं खलु। इदानीम् अतिसर्व इत्यत्र सर्वनाम अवयवस्य सर्वनामसंज्ञा नास्ति, त्वत्कपितृकः इत्यत्र अवयवस्य सर्वनामसंज्ञा अस्ति इत्यत्र युक्तिः काचित् प्रदर्श्यते, सा युक्तिर्न इत्येव उपपादनीयम्। किञ्चित् असम्बद्धं व्याख्यातुं तत् सम्यक् नास्ति इति निराकर्तव्यमस्ति। सत्यम्। इदानीं पश्यन्तु, अनङ्गकार्यत्वेन इति तथा आरभ्य एव कथयामः। अङ्गशब्दः समुदायपरः, तेन अतिसर्व इत्यत्र अङ्गस्य संज्ञापेक्षिता। कस्य संज्ञापेक्षते? स्मायादेशप्रवृत्तौ अङ्गस्य समुदायस्य सर्वनामसंज्ञा अपेक्षिता। सर्वनाम्नः अङ्गात् स्मायादिविधानात् अवयवमात्रस्य अवयवस्य सत्यपि सर्वनामत्वे दोषो नास्ति। अवयवस्य सत्यपि सर्वनामत्वे दोषो नास्ति। यत्र अङ्गसंज्ञा वर्तते तत्रैव सर्वनामसंज्ञा अपेक्षते। समुदायस्य अङ्गसंज्ञा खलु भवति। अङ्गसंज्ञा मया तु
षष्ठे अङ्गाधिकारः यः सः स्वीकृतः। न्यासकारोक्त अङ्गशब्दः समुदायपरः। समुदायस्य सर्वनामसंज्ञा अपेक्षते। समुदायस्य कुतः? अङ्गाधिकारे अङ्गात् सर्वनाम्नः परस्य ङेः स्मैस्य इति खलु व्याख्यायते। समुदायरूप यत् सर्वनाम तस्मात् अङ्गात् परस्य ङेः स्मैस्यात् इत्यर्थः। समुदायस्य इदानीं सर्वनामसंज्ञा नास्ति अधिसर्व इत्यत्र। सर्व इति अवयवस्य अस्ति चेदपि दोषो नास्ति, तस्य अङ्गत्वं नास्ति खलु। एवम् अवयवमात्रस्य सत्यपि सर्वनामत्वे दोषाभावः। समुदाये च तस्मिन् समुदाये इदानीम् अवयवस्यापि नास्ति इति उच्यते तत्र। समुदाये च समुदायार्थं प्रति सर्वादेः उपसर्जनत्वात् अतिसर्व इति समुदायार्थं प्रति अवयवस्य उपसर्जनत्वात् तदन्तस्य संज्ञा न भवति इति युक्तम्। तादृश उपसर्जनीभूतसर्वाद्यन्तस्य सर्वनामसंज्ञा न भवति इति वक्तुं शक्यते। तस्मात् अतिसर्व इत्यत्र दोषो नास्ति इति उच्यते। इह तु इह नाम सत्यं प्रथमं समुदायस्य सर्वनामसंज्ञा इति निषेधः कृतः। स्मायादेशविधानाय समुदायः अपेक्षितः। समुदायस्य सर्वनामसंज्ञा नास्ति, स्मायादेशः न भवति। तर्हि तदन्तविधिना अवयवस्य अस्ति चेत् तदन्तविधिना सर्वनामसंज्ञा समुदायस्य भवेत् खलु इति चेत् अवयवस्य समुदायार्थं प्रति उपसर्जनत्वात् तदन्तविधिनापि सर्वनामसंज्ञा न भवति। तस् एवञ्च सर्वथा स्मायादेशो न भवति इति तात्पर्यम्। इह तु इह त्वत्कपितकः इत्यत्र इह तु अवयवमात्रस्य सा चिकीर्षिता न समुदायस्य का सर्वनामसंज्ञा। अवयवमात्रस्य सा चिकीर्षिता न समुदायस्य। अवयवश्च स्वार्थमात्रप्रधानः इति स्यात् प्रसङ्गः। अवयवस्य इत्युक्ते इदानीम् अकच प्रत्ययः समुदायस्य न भवति इति न उच्यते। इत्युक्ते अङ्गस्य इति खलु उक्तम्। अङ्गस्य अनङ्गत्वेन एतस्य अनङ्गत्वेन समुदायकार्यत्वाभावः इत्यर्थः। स्मायादेशस्तु अङ्गकार्यं समुदायकार्यं तद् न भवति इति उपपादितम्। अस्य तु अकचः अनङ्गकार्यत्वेन समुदायकार्यत्वाभावेन अवयव प्रत्येव अवयवादेव अकच् भवति इत्यतः अवयवस्य च स्वार्थोपस्थापकत्वम् अस्ति। अतः सर्वनामसंज्ञा प्राप्ता, सा निषेधव्या। तदर्थं सूत्रम् आरभ्यते। भ्रमः जायते। इह तु अवयवमात्रस्य केवलस्य सा चिकीर्षिता न समुदायस्य युष्मच्छब्दस्य। अवयवश्च स्वार्थमात्रप्रधानः स्वार्थं बोधयति इति कृत्वा स्यात् प्रसङ्गः इति वैषम्यम् अस्ति इति आशयः। अतिसर्वाय इत्यत्र त्वत्कपितृकः इत्यत्र वैषम्यम् अस्ति इति सः मन्यते। वैषम्यम् अस्ति इति तत्र भेदः प्रदर्शितः तेन, तदपि न निराकरणेन ज्ञायते। अङ्गाधिकारे तदन्तविधेः सर्वसम्मतत्वेन अवयवमात्रे सत्यपि सर्वनामत्वे दोषो नास्ति इत्युक्तेः व्याहतत्वात्। पूर्वं तु अतिसर्वाय इत्यत्र अवयवमात्रे सर्वनामसंज्ञायाः सत्त्वेपि दोषो नास्ति, समुदायस्य संज्ञा चिकीर्षिता, समुदायस्य संज्ञा अपेक्षिता इति खलु उच्यते। अवयवस्य सर्वनामत्वम् अस्ति चेत् अस्माकं तदेव उत्तरम्। अवयवस्य सर्वनामत्वम् अस्ति चेत् आगतमेव समुदायस्यापि संज्ञा आगतैव। कुतः? तदन्तविधिना समुदायस्य अवश्यं प्राप्नोति। किञ्च अङ्गाधिकारे तदन्तविधेः सर्वसम्मतत्वेन अवयवमात्रे सत्यपि सर्वनामत्वे दोषो नास्ति इत्युक्तेः व्याहतत्वात्। अवयवस्य सर्वनामता अस्ति चेत् सर्वनाम्नस्मै इत्यादि कार्याणां केवलं सर्वनाम्नः इति न, सर्वनामान्तादपि प्रवृत्तिः अस्ति। कुतः? अङ्गाधिकारे अस्ति तत् कार्यम्। अङ्गाधिकारे तदन्तविधिरस्ति, तस्य च तदन्तस्य च। तस्मात् अतिसर्व इत्यत्रापि अवश्यं प्राप्नोति। अवयवस्य सर्वनामता अस्ति चेत् अवश्यं तत्र प्राप्नोति। तदन्तस्य सर्वनामसंज्ञा अस्ति इति न,
अङ्गाधिकारे तदन्तविधिरस्ति इत्यतः प्राप्नोति वारयितुं न शक्यते इति सर्वाद्यन्तस्य सर्वनामता अस्ति इत्यतः स्मायादेशो भवति इति न अवयवस्य सर्वनामता अस्ति चेत् तदन्तविधिना सर्वनामान्तस्यापि अङ्गस्य ग्रहणं भवति इत्यतः अतिसर्व इत्यत्र सर्वनामान्तमङ्गं लभ्यते तस्मात् स्मायादेशप्रसङ्गः अस्त्येव वारयितुं न शक्यते अंगाधिकारे तदन्तविधेः सर्वसम्मतत्वेन अवयवमात्रे सत्यपि सर्वनामत्वे दोषो नास्ति इत्युक्तेः व्याहतत्वात् अयुक्तत्वात् अंगाधिपरिभाषाया स्मै स्यादिति स्वग्रन्थविरोधाच्च पूर्वं न बहुव्रीहो इति सूत्रम् उपक्रम्य स्वयमेव व्याख्यातुं प्रक्रियाकौमुदीकारेण इदानीम् अतिसर्वाय इत्यादौ तदन्तविधिना अंगाधिकारे अस्ति इदं सूत्रमित्यतः तदन्तविधिना प्राप्नोति इति स्वयमेव उक्तं स्वग्रन्थविरोधे एव भवति इदानीं समुदायस्य नास्ति इति उच्यमाने अवयवस्य सर्वनामत्वे सत्यपि दोषो नास्ति समुदायः अपेक्षितः इत्यादि उच्यते खलु तद् स्वग्रन्थविरोधोऽपि अस्ति तत्र इदानीम् उभयोरपि भेदः प्रदर्शनीयः अस्ति तेन तु न्यासकारेणापि किमुक्तम् अतिसर्वाय इत्यत्र सर्वनामसंज्ञा नास्ति अवयवस्य त्वत्कपितृकः इत्यत्र सर्वनामसंज्ञा अस्ति को भेदः तयोः उभयत्रापि अन्यपदार्थस्य प्राधान्यमस्त्येव खलु वर्तिपदार्थस्य उपसर्जनत्वम् अस्त्येव खलु को भेदः तयोः इति भेदः प्रदर्शितः वस्तुतः भेदो नास्त्येव तेन भेदप्रदर्शनाय काचित् युक्तिः उक्ता प्रदर्शिता अत्र वस्तुतः तत्र भेद एव नास्ति यदि अवयवस्य सर्वनामसंज्ञा अस्ति इति स्वीक्रियते समुदायस्य सर्वनामसंज्ञा नास्ति चेदपि सर्वनाम्नस्मै इति सूत्रस्य अङ्गाधिकारे विद्यमानत्वेन तदन्तविधिना तत्र स्मायादेशः अवश्यं भवति समुदायस्य अपेक्षा नास्ति तत्र समुदायस्य सर्वनामसंज्ञायां किमपि कार्यं नास्ति त्वत्कपितृक इत्यस्य समुदायस्य नापेक्षते खलु तत्र प्रयोजनं नास्ति सत्यं तत्र युष्मच्छब्दः खलु सर्वादिगणे पठितः अतिसर्व इत्यादौ तदन्तविधिना प्राप्तिः शङ्क्यते त्वत्कपितृक इत्यादौ पितृशब्दः सर्वनाम नास्ति खलु अतः तदन्तविधिनापि तत्र शङ्का कर्तुं न शक्यते तत्र केवलम् अवयवे एव सर्वनामसंज्ञा शङ्कनीया आशङ्कनीया तदेव अङ्गशब्दं न्यासकारेण प्रयुक्तम् अन्यथा स्वीकृत्य सः व्याख्याति अङ्गन्नाम समुदायः अनङ्गत्वेन अगज्विधौ समुदायकार्यं न एतत् अवयवकार्यं तत्र संज्ञा प्राप्ता अतः निषिध्यते निषेधार्थं सूत्रम् आवश्यकम् अतिसर्वाय इत्यत्र नातीव आवश्यकम् एतत् सूत्रं तत्र तु समुदायस्य उपसर्जनत्वेन सर्वनामसंज्ञा नास्त्येव समुदायस्य उपसर्जनत्वेन इत्युक्ते अवयवस्य सर्वनामसंज्ञा अस्ति चेदपि दोषो नास्ति समुदायस्यैव यस्य समुदायस्य यस्मात् समुदायात् परस्य ङे प्रत्ययस्य स्मायादेशः चिकीर्षितः अस्ति तस्य समुदायस्यैव सर्वनामसंज्ञा अपेक्षते तत्तु नास्ति इदानीं तत्र अवयवस्य सर्व इति शब्दस्य सर्वनामसंज्ञा अस्ति चेदपि दोषो नास्ति इति तेन उक्तम् अतः तत्तु सिद्धान्तेन कृतं तदेव उत्तरम् अस्माकम् इदानीम् अवयवस्य भवता उच्यते खलु अवयवस्य सर्वनामसंज्ञा अस्ति चेदपि समुदायस्य तन्नास्ति यस्य यस्मात् समुदायात् परस्य ङे प्रत्ययस्य स्मायादेशो भवति तस्यैव सर्वनामता अपेक्षते तस्य समुदायस्य तत्तु इह नास्ति किन्तु अवयवस्य सर्वनामता अस्ति चेत् स अतिसर्व इत्यस्ति सर्व इत्यस्य सर्वनामसंज्ञा अस्ति तर्हि सर्वशब्दात् परस्यापि भवति सर्वनाम्नः परस्यापि भवति ङे प्रत्ययस्य स्मायादेशः तदन्तात् परस्यापि भवति अंगाधिकारे स्मायादेशो वर्तते अतः तदन्तविधिना तत्रापि स्मायादेशः दुर्वारः स्यात् अवश्यं स्यात् खलु तस्मात्
यतो हि अङ्गाधिकारे तदन्तविधिरस्ति इति त्वयापि उक्तं तस्मात् स्वग्रन्थविरोधः याति अतः स्मायादेशः कथमपि अत्र वारयितुं न शक्यते अतः एवं यदा भेदः प्रदर्शितः अतिसर्वाय इत्यत्र त्वत्कपितृकः इत्यत्र भेदः प्रदर्शितः अतिसर्वाय इत्यत्र सर्वनामसंज्ञा नास्ति अदस्ति चेदपि दोषो नास्ति त्वत्कपितृकः इत्यत्र अवयवस्य अस्ति इत्येवं तयोः वैषम्यं प्रदर्शितं खलु तन्न युक्तम् उभयत्रापि अवयवस्य सर्वनामसंज्ञा नास्ति बहुव्रीहौ कृते बहुव्रीहिसमासे सति एतत् सर्वं बहुव्रीहिसमासे सति चिकीर्षितेन यतो हि आरम्भः कथं कृतः यत् प्राचा व्याख्यातुं बहुव्रीहौ सर्वनामसंज्ञा न स्यात् इति खलु यथाश्रुतं स्वीकृत्य एतत् सर्वं व्याख्यानम् कुत्र अस्ति तदेव इह तु अतिसर्व इत्यपेक्षया त्वत्कपितृकः इत्यत्र वैषम्यं खलु वक्तव्यम् इह त्वत्कपितृकः इत्यत्र अवयवमात्रस्य सा चिकीर्षिता समुदायस्य न कुतः किं कार्यं कर्तव्यमस्ति अत्र अकच् प्रत्ययः प्राप्तः खलु अकच् प्रत्ययः कस्मात् युष्मत् शब्दात् अवयवात् अवयवस्य सर्वनामसंज्ञा प्राप्ता तस्यैव निषेधः इदानीं कर्तव्यः तदर्थं सूत्रम् आरब्धमिति इह तु अवयवमात्रस्य सा चिकीर्षिता न समुदायस्य अवयवश्च स्वार्थमात्रप्रधानः स्वार्थं बोधयति इति स्यात् प्रसङ्गः सर्वनामसंज्ञा प्रसङ्गः अस्ति इति तयोर्वैषम्यमस्ति इति इदं वैषम्य उपपादनमेव सम्यक् नास्ति इति अस्ति अतः अवयवस्यापि अन्यपदार्थबोधकत्वमेव अस्ति स्वार्थं विशेषणतया एव उपस्थापयति परन्तु तत्र स्वार्थबोधकत्वम् अस्ति इति एषः स्वीकरोति तदपि न अङ्गाधिकारे तदन्तविधेः सर्वसम्मतत्वेन अतिसर्वाय इत्यत्र दोषस्तु उद्धर्तुं न शक्यते अवश्यं दोषः स्यात् अङ्गाधिकारपरिभाषया स्मैस्यादि स्वग्रन्थविरोधाच्च अतः अयमाशयः प्राचीनग्रन्थस्य व्याख्यातुः तव अयमाशयः प्राक् प्रवृत्तापि संज्ञा पूर्वं समासात् पूर्वं वृत्तेः पूर्वं संज्ञा अस्ति खलु प्रवृत्तापि संज्ञा अर्थान्तरोपसंक्रमे सति घटा समासवृत्तेः पूर्वं सर्वादेः सर्वनामसंज्ञा भवति तर्हि यदा समासः जायते वृत्तिः जायते तदा एवम् अलौकिकप्रक्रियादशायां वा पूर्वं स्वतन्त्रः स्वार्थं यदा केवलं स्वातन्त्र्येण अर्थोपस्थापकः सर्वादिः यः वर्तते तस्य सर्वनामसंज्ञा वर्तते यतोहि प्रातिपदिकसंज्ञा समकालमेव खलु यथोद्देशपक्षे प्रातिपदिकसंज्ञा समकालमेव सर्वनामसंज्ञा विधीयते तस्मात् अत्र अस्ति यदा सुवुत्पत्तिर्भवति यदा च समासः प्राप्नोति सुबन्तानां तदा अर्थान्तरोपसंक्रान्तिः भवति अर्थान्तरोपसंक्रमः तत्सर्वं समासे सति इदानीं विशिष्टमर्थं बोधयति खलु केवलं स्वार्थमात्रबोधकत्वं तस्य नास्ति पांसूतकवति मया प्रातः उदाहरणं प्रदर्शितं राजपुरुष इत्यत्र राजपदं पुरुषार्थमपि बोधयति पुरुषपदं राजपदार्थमपि बोधयति अर्थान्तर उपसंक्रमः जायते तस्य अर्थान्तरं बोधयति स्वार्थविशिष्ट अर्थान्तरं बोधयति इति स्वातन्त्र्येण स्वार्थं न उपस्थापयति इत्यर्थः राजपुरुषः इत्यत्र यः राजशब्दः अस्ति तस्य राजमात्रार्थबोधकत्वं नास्ति स्वातन्त्र्येण मिश्रार्थं बोधयति सः मिश्रितमर्थम् एवम् एवम् एवं तथैव तदा केवलस्वार्थबोधकत्वं नास्ति एवं खलु किमर्थम् एतदागतम् अर्थान्तरोपसंक्रमः यदा जायते तदा सर्वनामता नास्ति यतोहि सर्वाद्यर्थबोधकत्वं नास्ति खलु सर्वार्थवाचकत्वं नास्ति तस्य अतः सर्वनामता सर्वनामसंज्ञापि अपगच्छति तर्हि
एवमुच्यते चेत् तदा अगजपि गच्छति संज्ञा नास्ति चेत्। त्वत्कपितृकः इत्यत्र युष्मत्सु पितृसु इत्यत्र युष्मत् शब्दः सर्वार्थवाचकः खलु, तत्र सर्वनामसंज्ञा अस्ति, अकच प्रत्ययः प्राप्तः, समासः जायते, इदानीम् अर्थान्तरोपसङ्क्रमः जायते, तदा सर्वनामसंज्ञा निवर्तते। सर्वार्थवाचकत्वं नास्ति इत्यतः सर्वनामसंज्ञा निवर्तते। निवर्तते चेत् तन्निमित्तकं यत् कार्यं तस्यापि निवृत्तिः, अकचः अपि निवृत्तिः, दोषो नास्ति अस्माकं। तदा त्वत्कपितृकः इत्येव रूपं भवति। एवमुच्यते चेत् अस्माकं दोषो नास्ति। एवमेव तर्हि अकचपि गच्छतु, ननु कार्यकालपक्षे स्मायाद्यर्थं पुनः संज्ञा अपेक्षिता। पूर्वम् अतिसर्व इत्यस्ति, सर्वमतिक्रान्तः, सर्वम् अतिक्रान्तः इति विग्रहे सर्वशब्दः स्वार्थम् उपस्थापयति इत्यतः सर्वनामसंज्ञा अस्ति। यदा समासः जायते तदा केवल सर्वार्थबोधकत्वं तस्य नास्ति, अर्थोपसङ्क्रान्तिः जायते, अतिसर्व इति जातम्। इदानीं सर्वनामसंज्ञा पूर्वं या दत्ता सा अपगता, अतिसर्वशब्दः ङे प्रत्ययः क्रियते। इदानीं सर्वनाम्नः स्मै इति कार्यस्य प्राप्तिः। सत्यं सत्यम्, उभयत्रापि दोषः वारणीयः खलु। अतिसर्व इत्यत्र स्मैभावः प्राप्तः, स्मैभावः सर्वनाम्नः सर्वनामसंज्ञा अस्ति चेत् भवति, तदा सर्वनामसंज्ञा अपेक्षते कार्यकालपक्षे। यथोद्देशपक्षः कार्यकालपक्षे इति पक्षद्वयं तु अस्ति, ज्ञायते। यथोद्देशपक्षे तु प्रातिपदिकसंज्ञा समकालमेव संज्ञा प्रवर्तते, सा इदानीं निवृत्ता, अकचिपि निवर्तताम्। परन्तु कार्यकालपक्षाश्रयणे यदा कार्यं क्रियते तदा एव संज्ञा कर्तव्या इत्यतः स्मैभावः यदा प्राप्तः तदा सर्वनामसंज्ञा प्राप्ता। तदा तु अस्य उपसर्जनत्वम् अस्ति खलु, अर्थान्तरोपसङ्क्रमः जातः अस्ति, सर्वार्थवाचकत्वं नास्ति, सा न प्राप्नोति। सम्यगेव तर्हि सम्यगेव। एवं यदि भवताम् आशयः तर्हि युज्यते। व्याख्यानस्य भवतां व्याख्यानस्य एवम् अभिप्रायश्चेत् तर्हि युज्यते। पश्यन्तु, अथ अयमाशयः प्राक् प्रवृत्तापि संज्ञा अर्थान्तरोपसङ्क्रमे सति गता, तर्हि अकजपि गच्छतु त्वत्कपितृकः इत्यादौ। ननु कार्यकालपक्षे स्मायाद्यर्थं पुनः संज्ञा अपेक्षिता, सा च दुर्लभा इत्याशयः चेत् युज्यते, अस्तु एवं। परन्तु प्रकृतग्रन्थस्य आशयः न सः। न बहुव्रीहो इति सूत्रप्रसङ्गे सः आशयः न वर्णयति। एवम् आशयश्चेत् उत्तममेव, सम्यक्, इष्टसिद्धिर्भवति, किन्तु प्रकृतग्रन्थस्य आशयो न सः। अस्तु एवं। नत्वसु प्रकृतग्रन्थार्थः न्यासग्रन्थविसम्बादेन इति न्यासकृन्मतम् इति वाक्यशेषविरोधः। न्यासग्रन्थम् आश्रित्य सः अर्थः भवता वर्ण्यमानः वर्तते, परन्तु एवमाशयं भवान् मनसि करोति यदि, तर्हि प्रकृतस्य विषयस्य सम्बद्धः विषयः न सः। कुत्र तदेव न बहुव्रीहो इति सूत्रव्याख्यानप्रसङ्गे इति न, यथोद्देशपक्षं कार्यकालपक्षं च आश्रित्य संज्ञा अस्ति, संज्ञा गता, अकचिपि निवर्तते, तत् निमित्तकं कार्यम् इत्यादि उच्यते खलु। पुनः संज्ञा कार्यकालपक्षे कर्तव्या अस्ति, सा न प्राप्नोति। एतत् सर्वं प्रकृतसूत्रस्य सम्बद्धो विषयः नास्ति। नत्वसु प्रकृतग्रन्थ इत्युक्ते प्राचीनैः यद्व्याख्यं तस्य आशयः कथञ्चित् भाष्यरीत्या वर्णयितुं शक्यते वा? न शक्यते इति, सर्वथा असङ्गतमेव व्याख्यातुम् इति अभिप्रायेण योच्यते। न्यासग्रन्थविसम्बादिनि इति न्यासकृन्मतम् इति वाक्यशेषविरोधः। न्यासग्रन्थः कथमस्ति इति अनुपदमेव उच्यते, मया तु पूर्वम् उक्तं। न्यासग्रन्थस्तु अनुपदमेव उदाहरिष्यते। तदेव पूर्वं आदौ पश्यतु, यत्तु प्राचोक्तं बहुव्रीहौ सर्वादेः सर्वनामता न स्यात् प्रियसर्वाय सूत्रकारपते बहुव्रीहौ न सर्वनामता भाष्यकारपते गुणत्वमात्रे इति प्राचीनग्रन्थः। ततः परं तेन व्याख्यात्रा किम् आनीतं? न्यासकार्ये निरुक्तं सा पङ्क्तिः आनीता।
अग्रिमवाक्यं न्यासकृतः। त्वत्कपितृको मत्कपितृकः इत्यत्र समासावयवयोः युष्मदस्मदोः सर्वनामत्वात् अनङ्गकार्यत्वेन अगत्य स माभूत् कप्रत्येव स्यादित्येतदर्थम् इदं सूत्रम् इति न्यासकृतमतम् इति तत्र योजितं खलु, तदानीतं खलु। तेन सह विरोधो भवति, तेन सह अर्थः न प्रतिपिपादयिषितः न्यासकारस्यापि, तस्मात् तद्विरोधोऽपि अस्ति इति न्यासकृतमतम् इति कृत्वा व्याख्यानम् आरब्धं खलु त्वया, अतः तद्विरोधोऽपि वर्तते। अस्तु, अग्रे गच्छामः। किञ्चित् एकवारं पठन्तु अनन्तरम् यदि न ज्ञायते पुनः आलोचयामः। यदपि व्याचक्षुः अङ्गम् अप्रधानम् अनङ्गकार्यत्वेन इति न्यासकारवाक्ये आगतं खलु, अङ्गकार्यत्वेन अनङ्गकार्यत्वेन इति। अङ्गशब्दस्य समुदायवाचकत्वं चेत् तन्निराकृतम्। अङ्गशब्दस्य इदानीम् अन्यः अर्थः इति कथयति सः। अङ्गम् अप्रधानम्, अप्रधानं नाम बाध्यम्। अङ्गं नाम अप्रधानम्, अप्रधानं नाम बाध्यं, बाध्यते तत्। तद्विरुद्धम् अनङ्गं, प्रधानं, बाधकम् इत्यर्थः। अङ्गम् अनङ्गम् इत्यनेन बाधकं बाध्यं च उच्यते, बाध्यं बाधकं च उच्यते इति। तथा च कप्रत्ययस्य अपवादत्वात् अगत्यात्, तत्र कथमस्ति न्यासकारपङ्क्तिः, अनङ्गकार्यत्वेन अगत्यात्, बाधकत्वेन अगत्यात्, कप्रत्ययं प्रबाध्य अगच् प्रवर्तेत, सः यथा न स्यात् तथा तदर्थम् एतत् सूत्रम् आरब्धम् इति खलु। अङ्गं नाम बाधकं, बाध्यम्, अप्रधानम्। अनङ्गं नाम बाधकम्, अनङ्गत्वेन इत्युक्ते बाधकत्वेन अगच् प्राप्तः। कस्य? कप्रत्ययस्य बाधकः अगच् प्राप्तः, सः निषेद्धव्यः। तथा च कप्रत्ययस्य अपवादत्वात् अगच् स्यादित्यर्थः इति। तदपि क्लिष्टं व्यर्थं च, तदपि क्लिष्टम्। अङ्गम् अप्रधानम् अस्माकं तन्त्रे तथा अङ्गशब्देन अप्रधानम् इति नास्ति। यद्यपि मीमांसकैः अङ्गाङ्गिभावः इत्यादि अङ्गं गुणप्रधानभावबोधनाय अङ्गाङ्गिभावः इति उच्यते, परन्तु अस्माकं तन्त्रे तादृश अङ्गशब्देन तत् न उच्यते। अङ्गशब्दः निमित्तपरः इत्यादि व्याख्यायते। अङ्गम् इत्यनेन पारिभाषिकम् अङ्गमपि स्वीक्रियते, यस्मात् प्रत्ययः तदादि प्रत्ययङ्गम्। अतः गुणभावः बाध्यः अनङ्गशब्देन बाधकः इति शब्दः नाश्रितः, तस्मात् क्लिष्टं व्याख्यानं तत्। प्रसिद्धत्वा अस्माकं तन्त्रे प्रसिद्धत्वाभावात् अप्रसिद्धत्वात्, एवं तदपि अस्ति। अतः अङ्गं नाम तत् संज्ञा एव स्वीक्रियते अस्माभिः। अस्माकं तन्त्रे अप्रसिद्धः अर्थः इत्यतः क्लिष्टम् इदं व्याख्यानं। तदपि क्लिष्टं व्यर्थं च, न्यासग्रन्थ असम्मतं च। अनङ्गत्वेन इत्युक्ते बाधकत्वेन अगच् भवति इति न्यासकारस्य आशयो न। यतोहि सः समुदायकार्यत्वेन समुदाये वर्तते, समुदायो हि विशेषे वर्तते इति वाक्यशेषः अस्ति। समुदायस्य उपसर्जनत्वमस्ति, स्मायादेशः समुदायकार्यम्, अङ्गकार्यम्, अङ्गमाश्रित्य प्रवर्तते इति तस्य आशयः। तेनापि न्यासकारेण प्रयुक्त अङ्गशब्दस्यापि बाध्यं बाधकम् इत्यर्थो न, अतः न्यासग्रन्थविरोधोऽपि वर्तते। इदानीं समुदायस्य संज्ञा अपेक्षते खलु, समुदायस्य अङ्गसंज्ञा अस्ति। अङ्गसंज्ञकः यः सर्वनामशब्दः अस्ति तस्मात् परस्य स्मायादेशः खलु भवति। तर्हि अङ्गं नाम किम् आश्रियते? यस्य सर्वनामता अस्ति तस्य अङ्गसंज्ञा भवेत्, यस्य अङ्गसंज्ञा अस्ति तस्य सर्वनामता भवेत्। तर्हि अङ्गं नाम किम्? यस्मात् प्रत्ययः तदादि प्रत्ययङ्गम्। अङ्गाधिकारी तत् पाठः, तत् सूत्रं पठितं सर्वनाम्नस्मै इत्यतः। अङ्गं नाम कीदृशं? व्याकरणे प्रसिद्धमेव अङ्गं स्वीकृतं, भवता व्याख्यातुम् अङ्गं न, न्यासकार असम्मतं तत्। यदपि व्याचक्षुः अङ्गमप्रधानं बाध्यं तद्विरुद्धम् अनङ्गं बाधकम् इत्यर्थः, तथा च कप्रत्यय अपवादत्वात् अगच् स्यात् इत्यर्थः इति। तदपि क्लिष्टं व्यर्थं च,
न्यासग्रन्थः असम्मतञ्च। तथा हि न्यासग्रन्थः कथमस्ति इति प्रदर्श्यते। केवलं पारायणं करिष्यामि, तद्व्याख्यानं तु कृतमेव। तथा हि त्वत्कपितृको मत्कपितृकः इति वृत्तिग्रन्थं व्याख्याय न्यासकारः उज्जग्राह। ननु ननु च अन्वर्थसंज्ञाकरणादेव अत्र संज्ञानिरासे कृते। एतद् बहुवारं श्रुतमस्ति, मया उक्तमस्ति। अन्वर्थसंज्ञाकरणादेव संज्ञानिरासे कृते अकच् न भविष्यति। न ह्यत्र सर्वार्थता सम्भवति विशेषविषयत्वात्। न ह्यत्र सर्वार्थता सम्भवति, तस्य विशेषविषयत्वादस्य। कुत्र? अतिसर्व इत्यादीनां विशेषे अवस्थानात्। सर्वेषां नाम सर्वनाम खलु। अन्वर्थसंज्ञा श्रीयते सर्वेषां नाम भवेत्। अतिसर्व इत्यादीनां तु उपसर्जनीभूतानां विशेषे अवस्थानं भवति इति। न ह्यत्र सर्वार्थता सम्भवति विशेषविषयत्वात्। नैतदस्ति। समुदायो हि विशेषे वर्तते। पूर्वपदं तु सर्वार्थतायाः अनपेतमेव। भवतु तर्हि अनयोः अनन्तरयोः त्वत्कपितृकः मत्कपितृकः इत्येतत् सूत्रविषयता इत्यनयोः एतत् सूत्रविषयता। एतत् सूत्रविषयता न बहुव्रीहौ इति निषेधविषयता। प्रियविश्वाय इत्यादेस्तु नोपपद्यते। तत्र तु इदं सूत्रं नावश्यकं। न हि प्रियविश्वादयः सर्वेषां नामानि। अन्वर्थसंज्ञा खलु आश्रियते। प्रियविश्वादयः सर्वेषां नामानि। नापि तदवयवभूतानां विश्वादिशब्दानां किञ्चित् सर्वनामकार्यम् उपपद्यते। अवयवस्य कार्यं तु अत्र नास्त्येव। स्मै प्रभृतीनाम् अङ्गकार्यत्वात् एवम् अङ्गशब्दः प्रयुक्तः। अयं न्यासग्रन्थः यथावत् आनीतः अत्र। स्मै प्रभृतीनाम् अङ्गकार्यत्वात् विश्वादिशब्दानाम् अनङ्गत्वात्। कोऽर्थः अङ्गशब्दस्य? अङ्गसंज्ञा खलु। तदेव अनङ्गत्वात्। एवं मन्यते। त्वत्कपितृको मत्कपितृकः इत्यत्र अकच् मा भूत् इत्येतदर्थं तावत् एतद् आरब्धव्यं न बहुव्रीहौ इति। प्रियविश्वाय इत्यादावपि विस्पष्टार्थं भविष्यति इत्येव। तद् असाधारणं प्रयोजनं न। असाधारणं प्रयोजनं तु त्वत्कपितृकः मत्कपितृकः इत्येव। एतत् न्यासकारग्रन्थः। अयं न्यासकार्यो ग्रन्थः। अनेन हि न्यासग्रन्थेन अङ्गसंज्ञा अनपेक्षत्वमेव अर्थो लभ्यते। अङ्गत्वम् अङ्गानपेक्षत्वेन अनङ्गत्वेन इत्यादौ अङ्गसंज्ञा एव न्यासकारग्रन्थेन गृह्यते खलु। अङ्गं बाध्यम् अङ्ग इत्युक्ते समुदायपरः इत्यादि त्वया उत्प्रेक्षितः अर्थः अत्र नास्ति। अनेन हि न्यासग्रन्थेन अङ्गसंज्ञा अनपेक्षत्वमेव अर्थो लभ्यते। स च स्वोत्प्रेक्षितव्याख्यायां दूरोत्सारिते एव। भवता यद्व्याख्यातं तत्र अङ्गसंज्ञा इति अर्थे एव नास्ति, दूरोत्सारित एव। तस्मात् भवदीयं व्याख्यानम् असम्बद्धम् इति दीक्षितानाम् आशयः। पुनः यदपि व्याचख्युः प्राचीनानाम् इत्युक्ते भाष्य आनुगुण्यं नास्ति, पूर्वोत्तरग्रन्थयोः सामञ्जस्यं नास्ति प्राचीनानां व्याख्याने। तत्सर्वमत्र निराकृतम्। यदपि व्याचक्षुः सूत्रवार्तिककृतोः अपि एतन्मतं सूत्रवार्तिककृतोरपि एतन्मतं तथापि न्यासकृता विवृतत्वात् न्यासकृतमतम् इत्युक्तम् इति। पूर्वम् इति न्यासकृतमतम् इति खलु उच्यते। त्वत्कपितृको मत्कपितृकः इत्यत्र समासावयवयोः युष्मतस्पदोः सर्वनामत्वात् अनङ्गकार्यत्वेन अकथ्या समाभू कप्रत्येव स्यात् इत्येतदर्थम् इदं सूत्रम् इति न्यासकृतम् इति सूत्रकारमतम्। इति सूत्रकारमतं। न्यासकारेण व्याख्यातमित्यतः न्यासकारमतम् इति उक्तं। तत् सूत्रकारमतम् इति व्याख्यातं तैः प्राचीनैः। तदपि न, न्यासकारेण उक्तत्वात् न्यासकृतमतम् इत्युक्तं, वस्तुतः सूत्रकारमतम् इति। यदपि व्याचक्षुः यद्यपि सूत्रवार्तिककृतोरपि एतन्मतं तथापि न्यासकृता विवृतत्वात् न्यासकृतमतम् इत्युक्तम् इति। तदपि स्थवीयः, स्थूलदृष्ट्या एव उच्यते। स्थवीयः स्थूलं व्याख्यानम् आपाततः दृष्ट्वा उच्यते।
सूत्रकारस्य मतं वार्तिककारस्य मतमिति। वार्तिककृत अस्य अर्थस्य अस्पृष्टत्वात् त्वत्कपितृकः मत्कपितृकः इत्यादि वार्तिककारः न उक्तवान्। संज्ञोपसर्जनप्रतिषेधे इत्येव वार्तिकमारब्धम्। न बहुव्रीहौ इति सूत्रे तत्र सर्वादिसूत्रे न बहुव्रीहौ इत्यत्र वार्तिककार्येण एषः अर्थः न स्पष्ट एव, अथवा वार्तिकमतम् इति न सङ्गच्छति। वार्तिककृत अस्य अस्पृष्टत्वात् न्यासकृत समासे कृते सति इत्यादि वदता त्वदुक्तार्थस्य दूरत्यक्तत्वेन तद्विवृतत्वाभावात्। न्यासकार्येण विवृतत्वा न्यासकृन्मतम् इति खलु उक्तम्। न्यासकार्येण विवरणं तु न बहुव्रीहौ इत्यस्य। बहुव्रीहि समासे सति इति न्यासकृता समासे कृते सति इत्यादि वदता त्वदुक्तार्थस्य त्वदुक्तार्थ बहुव्रीहौ पूर्वमुक्तं खलु। बहुव्रीहौ किमस्ति आरम्भः बहुव्रीहौ सर्वादे सर्वनामता न स्यात्। सूत्रकारमते बहुव्रीहौ न सर्वनामता गौणत्वं भाष्यकारमते गौणत्वमात्रे इत्यादि न्यासकारेण विवृतं न, किञ्च सूत्रकारेण इत्यपि उक्तं। तत् सूत्रकारसम्मतं स्यात्, सूत्रकारेण इति कथं भवति? तदपि विरोधः अस्ति, तदपि उच्यते। न्यासकारेण न्यासकृता समासे कृते सति इत्यादि वदता त्वदुक्तार्थस्य दूरत्यक्तत्वेन तद्विवृतत्वाभावाच्च। तद्विवरणं न्यासकारेण न कृतम्। इदानीम् आरम्भतः यदुक्तं बहुव्रीहौ सर्वनामता न स्यात् इति उक्तं खलु। इयं पङ्क्तिपुञ्जः यः अस्ति, बहुव्रीहौ सर्वनादेः सर्वनामता न स्यात् प्रियसर्वाय सूत्रकारमते बहुव्रीहौ न सर्वनामता भाष्यकारमते गौणत्वमात्रे त्वत्कपितृको मत्कपितृकः इत्यत्र समासावयवयोः युष्मदस्पदोः सर्वनामत्वात् अनङ्गकार्यत्वेन अकस्यात् समाभूत् इत्यादि यदस्ति इति न्यासकृन्मतम् इति। एतत् सूत्रवार्तिकयोर्मतम्, तथापि न्यासकारेण विवरणं दत्तम् इत्यतः न्यासकृन्मतम् इति उक्तं खलु। न भवितुं शक्नोति, तदेव निराकृतं। वार्तिककारेण अयमर्थः न स्पष्ट एव, तर्हि वार्तिककारमतं कथं? नास्ति खलु, अतएव निराकृतं। न भवति, तस्यापि न, तदेव उक्तं भोः, तदेव उच्यते तन्न युक्तम्। एतत् सूत्रवार्तिकमतं न्यासकारेण विवृतम्, अतः न्यासकृन्मतम् इत्युक्तं। सूत्रवार्तिकयोर्मतं न एतत्। एवं यदपि सूत्रवार्तिककृतोः अपि एतन्मतं, तथापि न्यासकृता विवृतत्वा न्यासकृन्मतम् इत्युक्तमिति तदपि स्थवीयः। वार्तिककृता अयमर्थः न स्पृष्टः। न्यासकृता विवृतम् इत्यपि न। न्यासकृता समासे कृते सति पूर्वमुक्तं खलु। पूर्वं यद् भवता यानि वाक्यानि प्रदर्शितानि तद् न्यासकारेण उक्तानि न तानि। इदानीं न बहुव्रीहौ इत्यस्य व्याख्या कथं कृता अस्ति? बहुव्रीहौ चिकीर्षित इति खलु, परन्तु बहुव्रीहौ कृते सति इति खलु व्याख्यानं क्रियते। तद् न्यासकृता तथा न विवृतम्। अतः बहुव्रीहौ कृते सति इति वदता न्यासकारविवृतत्वं नास्ति तस्य इति गम्यते। भवता सर्वम् असम्बद्धमेव उक्तं। सूत्रवार्तिकयोः एतन्मतं न्यासकारेण विवृतम्, अतः न्यासकृन्मतम् इति उच्यते। परन्तु सूत्रकारेण नोक्तं, वार्तिककारस्यापि इदं मतं न, न्यासकृतापि इत्थं न विवृतम् इत्यतः सर्वथा अयुक्तमेव उक्तम् इति। अतः बहु महत्त्वपूर्णविषयो नास्ति, तथापि प्राचीनानां निराकरणं
एव कर्तव्यमस्ति। यदप्याहुः न्यासकृच्छब्देन सूत्रकार एव विवक्षितः इति। न्यासकृन्मतम् इत्युक्ते न्यासं कः करोति? सूत्रन्यासं सूत्रकार पाणिनिः खलु। अतः न्यासकृन्मतम् इत्युक्ते न्यासकारपदेन सूत्रकार एव विवक्षितः इति। तदपि न, सूत्रकारमते बहुव्रीहौ इत्यादि ग्रन्थेन सह विरोधः। पूर्वं सूत्रकारमते बहुव्रीहौ सर्वनामतः नास्ति इत्युक्तम्, अनन्तरम् इदं न्यासकृन्मतम् इत्युक्तं। तर्हि सूत्रकारमतम् आरब्धुम् इदं न्यासकृतं मतम् इति, न्यासकृत् मतम् इति पुनः कथम् उच्यते? तस्मात् न्यासकृत् इत्यनेन सूत्रकारो न विवक्षितः। किञ्च मध्ये भाष्यकारस्य गौणत्वमात्रे इत्युक्तम्। सूत्रकारमतं तदेव अग्रे न्यासकृन्मतम् इत्युक्तम् इति कथयितुं मध्ये भाष्यकारस्य गौणत्वमात्रे इति उक्तम्। अतः सूत्रमते इत्येतत् विच्छिन्नं तत्रैव। अतः न्यासकृन्मतम् इत्येतत् पृथगेव। अतः न्यासकृच्छब्देन सूत्रकारः विवक्षितः इत्यपि व्याख्यानं न युक्तम्। न्यासकृच्छब्देन सूत्रकारे विवक्षितः इत्यादि तदपि न, सूत्रकारमते बहुव्रीहौ इत्यादि पूर्वग्रन्थेन सह विरोधः। भाष्यकारमते इति ग्रन्थेन तस्य विच्छिन्नत्वात्। पश्यतु, बहुव्रीहौ सर्वनामतेः सर्वनामता न स्यात्। सूत्रकारमते बहुव्रीहौ न सर्वनामता। सूत्रकारः नाम कः? पाणिनिः। अग्रे न्यासकृन्मतम् इत्यनेन कः स्वीकृतः? सूत्रकार एव। इदानीं सूत्रकृतः इति उक्तं खलु, अग्रे इदं न्यासकृन्मतम् इति उक्तम्। अतः तेन सह विरोधः इदानीम् अस्ति। अतः न्यासकृच्छब्देन सूत्रकारो न विवक्षितः। किञ्च नैव पूर्वं सूत्रकारमतेन इत्युक्तं तदेव न्यासकृन्मतम् इति अग्रे मया व्याख्यातम् इति यदि कथ्यते, तर्हि मध्ये भाष्यकारमते इति एका पङ्क्तिरस्ति, तेन सूत्रकारमते मतं तु विच्छिन्नं तत्र, पुनः तत् सूत्रकारमतं भवितुं नार्हति। तस्मात् अन्यदेव तत् भाष्यकारमते इति ग्रन्थेन तस्य विच्छिन्नत्वाच्च। तस्मादिह प्राचः एतावत् प्रायः तेन यत् व्याख्यातं प्रसादकृता तत्सर्वं निराकृतं। तस्मादिह प्राचः प्रक्रियाग्रन्थाः तद्व्याख्यातृग्रन्थाश्च आपातरमणीया एव इत्यास्तान् तावत्। प्राचीनैः एतस्य सूत्रस्य विवरणार्थं यद्व्याख्यानं कृतं न्यासपङ्क्तीनां विसंवादम् अपि कृत्वा तत्सर्वम् अयुक्तम्, आपातरमणीयं। केवलं स्थूलदृष्ट्या एव तैः सः ग्रन्थः दृष्टः, सूक्ष्मेक्षया न दृष्टम् इति। इत्यास्तान् तावत् श्रान्ता वयम्। यदि तु प्रक्रियाग्रन्थोऽपि कथञ्चित् भाष्य अविरोधेन व्याख्येयः। प्रक्रियाग्रन्थः इत्युक्ते पूर्वं पङ्क्तिद्वयं प्रदर्शितं खलु प्रक्रियाकौमुदीकारेण। बहुव्रीहौ सर्वादे सर्वनामता न स्यात्, प्रियसर्वाय सूत्रकारमते बहुव्रीहौ न सर्वनामता, भाष्यकारमते गौणत्वमात्रे। एतदेव प्रक्रियाग्रन्थस्य वाक्यानि इमानि। प्रक्रियाग्रन्थोऽपि कथञ्चित् भाष्य अविरोधेन व्याख्येयः, तर्हि पाठयन्ति दीक्षिताः कथं व्याख्यानं कर्तव्यमिति। तर्हि आग्रहः, तर्हि इत्थं व्याख्यायतां प्रक्रियाग्रन्थः। ननु प्रियविश्वाय इति गौणतया गतार्थम्। प्रक्रियाग्रन्थस्य इदं व्याख्यानमिदानीं ननु प्रियविश्वाय इति गौणतया गतार्थं, तत्र निषेधो नावश्यकः, गौणत्वादेव। अतो निष्कर्षमाः सूत्रकारमते इति। सूत्रकारमते बहुव्रीहौ सर्वनामतः नास्ति, भाष्यकारमते गौणत्वमात्रे इत्युक्तं। सूत्रकारमते इति बहुव्रीहाविति चिकीर्षिते सति इति शेषः। बहुव्रीहौ चिकीर्षिते सति सर्वनामता निषेधव्या नास्ति इति व्याख्येयं। भाष्य अविरोधेन व्याख्यानं कर्तव्यं चेत्। गौणत्वमात्रे इति मात्रशब्दः अवधारणे गौणत्वे एव, न तु ततः प्राक्। भाष्यकारमते गौणत्वे एव, न तु ततः प्राक्। भाष्यकारस्य किमुक्तवान्? चिकीर्षिते इति न उक्तवान् खलु। अकच्छरौ तु कर्तव्यौ प्रत्यङ्गं मुक्तसंशयौ, तकत्पितृकः इत्येव इष्टं खलु। गौणत्वे एव भाष्यकारमते
सर्वनामसंज्ञा निषेधः। ततः पूर्वं न अलौकिकप्रक्रियावाक्ये न। अतः भाष्यकारमते त्वकत्पितृकः इति भवति, सूत्रकारमते त्वत्कपितृकः इति भवति इति एतत् भाष्य अविरोधेन व्याख्यानं भवति। मात्रशब्द अवधारणे गौणत्वे एव न तु ततः प्राक्, तथा च सूत्रं प्रत्याख्यातम् इति भावः। एवञ्च भाष्यकारेण सूत्रं प्रत्याख्यातं त्वकत्पितृकः इत्येव रूपं भवति। सत्यम्, अस्माकं सिद्धान्तस्तस्तेव सूत्रकारमतस्य भाष्यकारमतस्य च ऐक्यमेव इति। इदानीं प्रक्रियाग्रन्थः आरब्धः खलु। बहु सूत्रकारमते बहुव्रीहौ सर्वनामनिषेधः, सर्वनामता निषेधः। भाष्यकारमते गौणत्वमात्रे, तयोः वाक्ययोः व्याख्यानम् इत्थं कर्तव्यं। सूत्रकारमते बहुव्रीहौ चिकीर्षिते सर्वनामत्वनिषेधः। एवं खलु, बहुव्रीहौ चिकीर्षिते सति इति खलु व्याख्यायते। तदा तन्मते किं भवति रूपं? त्वत्कपितृकः इति भवति। भाष्यकारमते गौणत्वमात्रे, मात्रशब्दस्य कार्त्स्नम् इत्यर्थः स्वीकृतः सिद्धान्ते। इदानीं मात्रशब्दस्य अवधारणम् अर्थः स्वीक्रियते। गौणत्वमात्रे, गौणत्वे एव, ततः पूर्वं न। सिद्धान्तस्य अस्य च मिश्रणं न क्रियताम्। प्रक्रियाग्रन्थस्य व्याख्यानम् इत्थं कर्तव्यं भवति। यदि भाष्य अविरोधेन व्याख्यानं कर्तव्यम्, इत्थं व्याख्यातव्यं भवति। तदा तु बहुव्रीहौ सर्वनामता निषिध्यते सूत्रकारमते। बहुव्रीहौ इति सप्तमी अस्ति, तत् चिकीर्षिते इति वक्तव्यं। तदा अलौकिकप्रक्रियावाक्ये सर्वनामसंज्ञा निषेधः सूत्रकारमते इत्युक्तं भवति। भाष्यकारमते गौणत्वमात्रे, गौणत्वमात्रे इत्युक्ते गौणत्वे एव, न तु ततः पूर्वम्। इत्युक्ते बहुव्रीहि समासः क्रियते, ततः परमेव निषेधः। ततः पूर्वम् अलौकिकप्रक्रियावाक्ये निषेधो न। तत्र सर्वनामसंज्ञा अस्ति, अकज् भवति, त्वकत्पितृकः इति भवति। तदेव रूपं भाष्यकारमते इष्टं। तर्हि एतत् सूत्रं नावश्यकं। यथोत्तरं मुनीनां प्रामाण्यं। सत्यं। कप्रत्ययः ततः पूर्वं तु नास्ति खलु। भाष्यकारमते गौणत्वे सत्येव सर्वनामसंज्ञा निषेधः, ततः पूर्वं न। ततः पूर्वं न इत्युक्ते अलौकिकप्रक्रियावाक्ये निषेधो न। तर्हि किं भवति? अलौकिकप्रक्रियावाक्ये सर्वनामसंज्ञा अस्ति चेत् अकच् प्रत्ययः भवति, समासेपि श्रूयते, रूपं भवति त्वकत्पितृकः इति। तदेव रूपं सिद्धान्तेपि साधितं खलु। एवञ्च सिद्धान्त अविरोधेन इत्थं व्याख्यातुं शक्यते प्रक्रियाग्रन्थोऽपि। तथा व्याख्यायताम्। पूर्वोक्तं सर्वं व्याख्यानं न युक्तम्, एवं व्याख्यानं कर्तव्यम्। तथा च सूत्रं प्रत्याख्यातमिति भावः। न्यासकृन्मतस्य तु अतिफल्गुत्वात्, न्यासकारेण उक्तं खलु अतिसर्वाय इत्यत्र नावश्यकम्। अत्र अवयवे सर्वनामता अस्ति इत्यादि, बहुव्रीहौ कृते सति इत्यादि, तत्सर्वम् अतिफल्गु, अत्यन्तं तुच्छम् इति। न्यासकृन्मतस्य तु अतिफल्गुत्वात् स्वरूपव्याक्रियैव पराक्रिया इत्याशयेनाह। अतः केवलं वाक्यस्वरूपमादाय एव व्याख्यानं कृतम्, अन्ततः न दृष्टम्। स्वरूपव्याक्रिया एव पराक्रिया, पराक्रमः तस्य। वाक्यस्वरूपं व्याख्यातवान् केवलम्, अतः भाष्यादि अर्थः न गृहीतः तेन इति उच्यते। स्वरूपव्याक्रिया एव पराक्रिया, तस्मात् इत्यत आह। इत्यतः प्रकृतग्रन्थः इदानीं प्रकृतमनुसरामः। त्वत्कपितृक इत्यादि, त्वत्कपितृक इत्यादि कुत्र अस्ति? कौमुद्याम्। एतत् सर्वं मनसि कृत्य त्वत्कपितृकः बहुव्रीहौ चिकीर्षिते सर्वनामसंज्ञा न स्यात् इत्यर्थः। त्वत्कपितृको मत्कपितृकः। भाष्यकारेण तु त्वकत्पितृको मकत्पितृकः इति रूपे इष्टापत्तिं कृत्वा, भाष्यकारस्तु इष्टापत्तिं कृत्वा सूत्रमेतत् प्रत्याचख्यौ। यथोत्तरं मुनीनाम् इति कौमुदीग्रन्थः। तत्र आगता वयम् इदानीं कौमुदीग्रन्थं प्रति। न्यासकृन्मतस्य तु अतिफल्गुत्वात् स्वरूपव्याक्रियैव पराक्रिया इत्याशयेनाह त्वत्कपितृकः इत्यादि। एतच्च प्राचीनतत्तद्ग्रन्थपरिशीलनशालिभिः विभावनीयम्। बुधैः
प्राचीनग्रन्थान् परिशील्य सर्वैः बुधैः एतद् विचारणीयम्। प्रकृतमनुसरामः। बहु उक्त्वा अन्यत्र नीत्वा प्रक्रियाग्रन्थं प्रति प्रकृतो विषयः परित्यक्तः खलु इति प्रकृतमनुसरामः। संज्ञाकार्यं संज्ञोपसर्जनीभूतास्तु न सर्वादयः। तेन उपसर्जनानां संज्ञाभूतानां च सर्वनामसंज्ञा नास्ति। अन्तर्गणकार्यं सर्वनामसंज्ञानिमित्तकं च कार्यं न भवति। किमस्ति कौमुदीग्रन्थः? संज्ञाकार्यं सर्वनाम्नस्मै महासंज्ञाकरणेन तदनुगुणानामेव गणे सन्निवेशात्। तदेव तदपि सङ्गृह्य संज्ञोपसर्जनीभूतास्तु न सर्वादयः इत्येतत् कथं सङ्गृहीतं? महासंज्ञाकरणेन तदनुगुणानामेव गणे सन्निवेशात्। तेन संज्ञोपसर्जनेषु संज्ञाकार्यम् अन्तर्गणकार्यं च नास्ति। सर्वो नाम कश्चित् तस्मै सर्वाय, सर्वमतिक्रान्तः अतिसर्वः तस्मै अतिसर्वाय इत्येव। संज्ञाकार्यं नाम सर्वनाम्नस्मै, सर्वनामसंज्ञाप्रतिबद्धम् एतत् कार्यं सर्वनाम्नस्मै इति। अन्तर्गणकार्यं नाम त्यदादीनामः इति। तम् अतिक्रान्तः किं भवति रूपं? तम् अतिक्रान्तः अतितत् अन्यपदार्थस्य प्राधान्यं, तत्पदार्थस्य अप्राधान्यम् उपसर्जनत्वम् इत्यतः सर्वनामसंज्ञा नास्ति। त्यदादीनामः इति अन्तर्गणकार्यम् अदृड्डतरादिभ्यः पञ्चभ्यः इत्यादि। अन्तर्गणकार्यमिति अदृड्डतरादिभ्यः त्यदादीनामः तदोस्सस्सावनन्तयोः इत्यादिकं न भवति तत्र। एतावता नवहूर्यः इति सूत्रं समाप्तमिति एकवारं पठन्तु। मध्ये शब्दरत्नं वर्तते किञ्चित्, बहु नास्ति, केनचित् पठितुं शक्यं? पठ्यताम्। यदपि व्याचख्युः त्वं पिता यस्य इत्यादौ विग्रहवाक्ये प्राप्ता संज्ञा निषिध्यते इति, तदपि न। विग्रहवाक्यं हि लौकिकम् अलौकिकं वा विवक्षितं नाद्यः। प्रक्रियावाक्ये अयं निषेधः न तु लौकिक इति कैयटग्रन्थविरोधात्। पारायणं न करोतु। प्रकृतसन्दर्भगतपूर्वापरस्वग्रन्थविरोधाच्च न द्वितीयः। तस्य युष्मत्सु पितृसु इति आकारत्वेन त्वं पिता इति आकारकत्वायोगात्। यदपि व्याचख्युः ननु अतिसर्वादौ संज्ञा न प्रवर्तते, त्वत्कपितृकादौ तु प्रवर्तते इत्यत्र किं विनिगमकम् इत्यत आह अनङ्गकार्यत्वेनेति। अङ्गशब्दः समुदायपरः, तेन अतिसर्व इति अङ्गस्य संज्ञा अपेक्षिता। सर्वनाम्नः अङ्गात् स्मायादिविधानात् अवयवमात्रस्य सत्यपि सर्वनामत्वे दोषाभावात्। समुदाये च समुदायार्थं प्रति सर्वादेः उपसर्जनत्वात् तदन्तस्य संज्ञा न भवतीति युक्तम्। इह तु अवयवमात्रस्य सा चिकीर्षिता न तु समुदायस्य। अवयवश्च स्वार्थमात्रप्रधान इति स्यात् प्रसङ्गः इति वैषम्यम् अस्तीत्याशय इति। तदपि न। अङ्गाधिकारे तदन्तविधेः सर्वसम्मतत्वेन अवयवमात्रे सत्यपि सर्वनामत्वे दोषः नास्ति इति इत्युक्तेः व्याहतत्वात्। अङ्गाधिकारपरिभाषया स्मै स्यात् इति स्वग्रन्थविरोधाच्च। अथ अयमाशयः प्राक्प्रवृत्तापि संज्ञा अर्थान्तर उपसंक्रमे सति गता इति। अर्थान्तरोपसंक्रमे सति गता, पूर्वं संज्ञा कृता, यदा समासः क्रियते अर्थान्तरोपसंक्रान्तिः जाता, तदा पूर्वं प्रवृत्ता संज्ञा गता। तत्र शब्दरत्नमस्ति। अर्थान्तरोपसंक्रमे सति गता इति। तेन अतिसर्वाय इत्यादौ न दोषः। इदानीं संज्ञा नास्ति, पूर्वं समासात् पूर्वं संज्ञा प्रवृत्ता आसीत्, यदा समासः क्रियते
अर्थान्तरोपसङ्क्रमः जायते तदा संज्ञा निवृत्ता दोषो नास्ति तर्हि अगजपि गच्छतु पुनः संज्ञा तु न प्रवर्तते अतिसर्व इत्यत्र इदानीं पुनः संज्ञा भवतु पुनः संज्ञा तु न प्रवर्तते कुतः उपसर्जनत्वात् तस्य इदानीं संज्ञोपसर्जनानां निषेधात् पाठात् पर्युदासेन तदन्तग्रहणेनापि न संज्ञा तर्हि सर्वाद्यन्तत्वेन सर्वनामसंज्ञा भवतु इति चेत् उपसर्जनानां सर्वादित्वमेव नास्ति इत्युक्तं मुख्यार्थबोधकानामेव गणे पाठः अस्ति पाठात् पर्युदासेन अतिसर्वशब्दघटकस्य सर्वशब्दस्य सर्वनामता सर्वादिगणे प्रवेशाभावात् सर्वनामता नास्ति पाठात् पर्युदासेन इत्यस्य इदानीं संज्ञोपसर्जनभिन्नाः सर्वादयः ये सन्ति तेषां सर्वनामसंज्ञा भवति इत्यर्थः अयं परिदासः सर्वादीनि सर्वनामानि इति खलु उच्यते सर्वादीनि कानि संज्ञोपसर्जनभिन्नानि तदेव परिदासः संज्ञाभूताः एवं उपसर्जनभूताश्च बहिरेव सन्ति गणे न प्रविष्टाः तद्भिन्नाः एव गणे सन्ति गणे पठ्यन्ते तेषां सर्वनामसंज्ञा भवति पाठात् पर्युदासेन तदन्तग्रहणेनापि न संज्ञा अर्थान्तरसङ्क्रमात् पूर्वं तु स्मैभावस्य न प्रवर्तते तर्हि पूर्वमेव अर्थान्तरसङ्क्रमात् पूर्वमेव स्मैभावः क्रियताम् अतिसर्वाय इत्यत्र पूर्वं तु स्मैभावो न भवति सर्वम् सर्वा अम् अति इत्यवस्थायां तु स्मैभावस्य प्रसक्तिर्नास्ति यदा सर्वनामता आसीत् यदा अर्थान्तरोपसङ्क्रमः जातः सर्वनामता निवृत्ता इदानीं स्मायादेशः कर्तुं न शक्यते अर्थान्तरसङ्क्रमात् पूर्वं तु स्मैभावस्य न प्रवृत्तिः अकच् प्रवृत्तिस्तु ततः प्राग् अस्त्येव अर्थान्तरोपसङ्क्रमात् पूर्वम् अकच् प्रवृत्तिस्तु अस्त्येव यतोहि स्मैभावस्य प्रवृत्त्यर्थं विभक्तिः अपेक्षते अङ्गसंज्ञा अपेक्षते अकच् प्रवृत्त्यर्थम् अङ्गसंज्ञादिकं नापेक्षते खलु तस्मात् अर्थान्तरोपसङ्क्रमात् पूर्वम् अकचः प्रवृत्तिः अस्ति त्वत्कवितृकः इत्यादौ अतिसर्वाय इत्यत्र चतुर्थेकवचनं ङे प्रत्ययः कस्मात् कृतः अतिसर्वशब्दात् कृतः तर्हि समासात् पूर्वं सर्वशब्दस्य सर्वनामसंज्ञा अस्ति इत्यतः तत् स्मायादेशः कर्तुं शक्यते वा विभक्तिरेव नोत्पन्ना तदा समासात् यदा ङे प्रत्ययः उत्पद्यते ततः परं खलु स्मैभावः कर्तव्यः तदा तु उपसर्जनत्वात् सर्वनामसंज्ञैव नास्ति स्मायादेशो न भवति अकच् विषये तु एवं वक्तुं न शक्यते अर्थान्तरोपसङ्क्रमात् पूर्वं तस्य प्रवृत्तिः अस्त्येव अतः सा वार्यते न बहुव्रीहौ इत्यनेन अकच् प्रवृत्तिस्तु ततः प्राग् अस्त्येव इति तन्निवृत्तये इदं सूत्रम् इत्यभिमानः अभिमान इत्यनेन अरुचिः तदपि रूपं नास्ति खलु त्वकत्पितृकः इत्येव इष्टमिति तर्हि अगजपि गच्छतु गच्छत्विति निमित्तापाय परिभाषया इति भावः निमित्तापाये नैमित्तिकस्याप्यपायः निमित्तं किं सर्वनामता गच्छति चेत् निमित्तकस्य अगजः अपि निवृत्तिः ननु कार्यकालपक्षे स्मायाद्यर्थं पुनः संज्ञा अपेक्षिता सा च दुर्लभा इत्याशयः इति चेत् दुर्लभा नाम उपसर्जनत्वा इति शेषः उपसर्जननिषेधात् संज्ञोपसर्जनीभूताः न सर्वादयः इत्युक्तत्वात् तर्हि अस्तु एवं न तु असौ प्रकृतग्रन्थार्थः न्यासग्रन्थविसंवादेन इति न्यासकन्मतम् इति वाक्यशेषविरोधः न्यासग्रन्थविसंवादेन इति न्यासकन्मतम् इति वाक्यशेषविरोधः न्यासग्रन्थस्तु अनुपदमेव उदाहरिष्यते न्यासग्रन्थः कथमस्ति इति अनुपदमेव उदाहरिष्यते यदपि व्याचख्युः अङ्गम् अप्रधानं बाध्यं तद्विरुद्धम् अनङ्गं बाधकमित्यर्थः तथा च कप्रत्ययौ अपद इत्यर्थ इति तथा च कप्रत्यय अपवादत्वात् अकच् स्यात् इत्यर्थ इति तदपि क्लिष्टं व्यर्थं च न्यासग्रन्थः असम्मतः इत्यर्थ इति अनङ्गकार्यत्वेन इत्यस्य अर्थः
तद्विरुद्धम् अनङ्गं बाधकम् इत्यर्थः। कस्य अनङ्गकार्यत्वेन इत्यस्य अर्थः। न्यासग्रन्थासम्मतश्च असम्मतञ्च क्लिष्टमिति तत्त्वं तु स्पष्टमेव। क्लिष्टं नाम अत्र तन्त्रे तस्य अर्थस्य अप्रसिद्धत्वात्। न्यासग्रन्थ असम्मतिम् उपपादयन् अङ्गकार्यत्वेन इत्यस्य वैयर्थ्यम् उपपादयति। न्यासग्रन्थ असम्मतञ्च कथम् इति चेत् अग्रे उपपाद्यते। तथा हि त्वत्कपितृको मत्कपितृक इति वृत्तिग्रन्थं व्याख्याय न्यासकार उज्जग्राह। ननु च करणादेव अत्र संज्ञा निरासे कृते अकच् न भविष्यति। न हि अत्र सर्वार्थता सम्भवति विशेषविषयत्वात् नैतदस्ति। समुदायो हि विशेषे वर्तते पूर्वपदं तु सर्वार्थताया अनपेतमेव। भवतु तर्हि अनयोः अनन्तरयोः एतत् सूत्रविषयता प्रियविश्वा इत्यादेस्तु नोपपद्यते। प्रियविश्वाय इत्यादेस्तु नोपपद्यते। न हि प्रियविश्वादयः सर्वेषां नामानि नापि तदवयभूतानां विश्वादिशब्दानां किञ्चित् सर्वनामकार्यम् उपपद्यते स्मै प्रभृतीनाम् अङ्गकार्यत्वात्। विश्वादिशब्दानाम् अनङ्गत्वात्। एवं मन्यते त्वत्कपितृको मत्कपितृक इत्यत्र अकच् मा भूत् इत्येतदर्थं पूर्वं नश्चित्त सर्वार्थता सम्भवति विशेषविषयत्वात् इति अस्ति शब्दरत्नमस्ति। अन्यपदार्थविशेषणत्वात् समुदायार्थ अन्यपदार्थं प्रति विशेषणम् इति। समुदायो हि तस्यैव तद्विशेषणत्वम् इत्यभिमानः। समुदायो हि विशेषे वर्तते। अन्यपदार्थं प्रति विशेषणत्वं समुदायस्यैव। वयं तु कथयामः अवयवार्थः समुदायार्थं प्रति उपसर्जनीभूत इति। स तु समुदायार्थ एव अन्यपदार्थं प्रति विशेषणीभूतः इति कथयति। एवं मन्यते त्वत्कपितृको अनन्तरयोरिति त्वत्कपितृकः मत्कपितृकः इत्यनयोः एतत् सूत्रविषयता अस्तु। अबहूर्यः इति सूत्रविषयता। अग्रे एवं मन्यते अङ्गसंज्ञानपेक्षत्वमेव अर्थः इति। एवञ्च अनुपदोक्ते यदपीति पक्षे कप्रत्यय अपवादत्वस्य अकचित् प्रसिद्धत्वादेव उक्तरीत्या तदुक्तिर्व्यर्था इति। अङ्गशब्दः बाध्यपरः अप्रधान अर्थकः बाध्यम् इत्यर्थकः। अनङ्गम् इत्युक्ते बाधकमिति। तर्हि अङ्ग अनङ्ग इत्यनयो इति शब्दाभ्यां बोधनीयमिति नास्ति। कप्रत्ययः इति सामान्येन विधाय अज्ञाते कुत्सिते इत्यादि सूत्रैः सामान्येन कप्रत्ययं विधाय अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इत्येवं विशेषेण विधानात् तस्य अपवादत्वं प्रसिद्धमेव। तस्मात् अङ्गशब्दस्य बाध्यम् अनङ्गशब्दस्य बाधकम् इत्यर्थम् अप्रसिद्धं स्वीकृत्य बाध्यबाधकभावकथनं व्यर्थम् इत्याशयः। एवञ्च अनुपदोक्ते यदपीति पक्षे कप्रत्यय अपवादत्वस्य अकचित् प्रसिद्धत्वादेव उक्तरीत्या तदुक्तिः अङ्ग अनङ्गशब्दाभ्यां तदुक्तिः व्यर्था इति बोध्यम्। कियत्पर्यन्तमागतं भवता? एवं मन्यते त्वत्कपितृको मत्कपितृक इत्यत्र अकच् मा भूत् इत्येतदर्थं तावत् एतदारब्धव्यम्। प्रियविश्वाय इत्यादौ अपि विस्पष्टार्थं भविष्यति इति। अनेन हि न्यासग्रन्थेन अङ्गसंज्ञा अनपेक्षत्वम् एव अर्थलभ्यते। अनपेक्षत्वमेव अर्थ इति लभ्यते। अङ्गसंज्ञानपेक्षत्वमेव अर्थः लभ्यते। स च अङ्गसंज्ञायाः अनपेक्षत्वम् इत्येव अर्थो लभ्यते, न तु अङ्गशब्दस्य भवदुक्तरीत्या अर्थः। स च स्वोत्प्रेक्षितव्याख्यायां दूरोत्सारित एव। अङ्गसंज्ञा इत्यर्थस्तु भवता व्याख्याते नास्त्येव। यदपि व्याचख्युः यद्यपि सूत्रवार्तिककृतोरपि एतन्मतं तथापि न्यासकृता विवृतत्वात् न्यासकृन्मतमित्युक्तमिति। तदपि स्थवीयः। वार्तिककृता अस्यार्थस्य अस्पृष्टत्वात्। न्यासकृता समासे कृते सति इत्यादि वदता त्वदुक्तार्थस्य दूरत्यक्तत्वेन तद्विवृतत्वाभावाच्च। यदप्याहुः न्यासकृच्छब्देन सूत्रकार एव विवक्षितः इत्यादि तदपि न।
सूत्रकारमते बहुव्रीहौ इत्यादि पूर्वग्रन्थेन सह विरोधात् भाष्यकारमते तु इति ग्रन्थेन तस्य विच्छिन्नत्वाच्च तस्मात् इह प्राचः प्रक्रियाग्रन्थास्तद्व्याख्यातृ तस्मादिह प्राचः प्रक्रियाग्रन्थाः तस्मादिह प्राचः प्रक्रियाग्रन्थाः तद्व्याख्यातृग्रन्थाश्च आपातरमणीयाः एव इत्यास्तं तावत्। यदि तु प्रक्रियाग्रन्थोऽपि कथञ्चित् भाष्य अविरोधेन व्याख्येयः इति अत्याग्रहः तर्हि इत्थं व्याख्यायताम् ननु प्रियविश्वाय इति गौणतया गतार्थम् अतः निष्कर्षमाह सूत्रकारमत इति बहुव्रीहौ इति चिकीर्षिते सति इति शेषः गौणत्वमात्रे इति मातृशब्दो अवधारणे गौणत्वे मातृशब्दो अवधारणे गौणत्वे एव न तु ततः प्राक् तथा च सूत्रं प्रत्याख्यातमिति भावः। न्यासकृन्मतस्य तु अतिफल्गुत्वात् स्वरूपव्याक्रियैव पराक्रिया इत्याशयिनः त्वत्कपितर्को मत्कपितर्क इति एतच्च प्राचीनतत्तद्ग्रन्थपरिशीलनशालिभिः विभावनीयं प्रकृतमनुसरामः। एतावता बहुव्रीहो इति सूत्रस्य व्याख्या सम्पन्ना। तृतीया समासे इत्यस्ति कौमुदी अस्ति। तृतीया समासे प्रागुक्तं न स्यात् सर्वनामसंज्ञा न स्यात् यः सर्वनामता न स्यात्। मासपूर्वाय मासेन पूर्वः मासपूर्वः तृतीया समासो वर्तते। अत्र कः समासः? पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्ष्णैः पूर्वशब्दः वर्तते खलु। एतैः तृतीयान्तं समस्यते। अतः मासेन इति तृतीयान्तं पूर्व इति सुबन्तेन समस्यते। मासपूर्वः तत्र तृतीया समासेऽपि सर्वनामसंज्ञा न भवति। तृतीया समासे सर्वनामसंज्ञा न भवति। नभूरिहौ इतिवत् द्वन्द्वे च इतिवत् तृतीया समासस्य सर्वनामता नास्ति। कुतः? पूर्वशब्दः तत्र अस्ति खलु सर्वादिगणे पठितः। अतः तदन्तविधिना सर्वनामसंज्ञा प्राप्ता तन्निषिध्यते मासपूर्व इत्यस्य। तेन मासपूर्वाय मासेन पूर्वः मासपूर्वः तस्मै मासपूर्वाय तावदेव न तृतीया समासस्य यद्वाक्यं च अलौकिकप्रक्रियावाक्यं नात्र। मासेन पूर्वः तस्मै मासेन पूर्वाय तस्मिन् वाक्येऽपि सर्वनामसंज्ञा निषिध्यते। एवं कथं तत्र वाक्यं स्वीक्रियते? सम्यगेव विभाषा दिक्समासे बहुव्रीहो इत्यतः समासे इति वर्तते। समासे इति वर्तमाने पुनः समासे इति खलु अस्ति। परन्तु एवं व्याख्यायते तृतीया समासे असमासे इति तृतीया समासे इति वर्तते एव। इह असमासे इत्यर्थः। तृतीया असमासे तृतीया समासे इति वर्तते। तृतीया समासे सर्वनामसंज्ञा न भवति। असमासेऽपि असमासः इत्युक्ते समासभिन्नः तत्सदृशः। समासः कः? तृतीया समासः। तृतीया समासभिन्नः तत्सदृशः। तृतीया समासभिन्नः तत्सदृशः कः भवति? किञ्चित् साम्यं खलु वक्तव्यं। तद्भिन्नस्तत्सदृशः इति खलु वक्तव्यं। सादृश्यं कथम् उच्यते? तृतीया समासस्य यः अर्थः तमर्थं बोधयितुं यद्वाक्यं तत्र किं वाक्यं? लौकिकवाक्यं विग्रहवाक्यं। तेन मासपूर्वः इत्यर्थः मासेन पूर्वः इति वाक्यात् खलु प्रतीयते। मासटापूर्वसु इति यद् अलौकिकप्रक्रियावाक्यं तस्य तु अर्थबोधकत्वं नास्ति। तस्मात् मासपूर्वः इत्यर्थं बोधयितुं यद्वाक्यम् ईष्टे समर्थं भवति तस्य वाक्यस्य ग्रहणम् असमासे इत्यनेन।
समासभिन्नं तत्सदृशं पर्युदासः अस्ति अत्र। अतः तृतीयासमासस्य यद्वाक्यं समानार्थकं यद्वाक्यं तस्मिन् वाक्ये सर्वनामता नास्ति। तृतीयासमासार्थेति इह पूर्वसदृश इति विहितः समासो गृह्यते। किमिति? नूनं न बहुव्रीहौ तत्र सर्वत्रापि सप्तमी विभक्ति विभक्त्यन्ते निर्देशकतः। न बहुव्रीहौ तृतीयासमासे द्वन्द्वे च तावदेव। त्रिष्वपि न बहुव्रीहिः द्वन्द्वः तृतीयासमासः इत्येव अर्थो विवक्षितः। समुदायस्यैव निषेधः। तदेव स एव सिद्धान्तः। अत्र प्रकरणे सर्वत्रापि प्रथमार्थिका सप्तमी इति उक्तम्। तदा तु नास्ति। सप्तम्यर्थे सप्तमी विभक्तिः सप्तम्यर्थे एव इति आश्रित्य चिकीर्षिते इति पदम् अध्याहृतम्। अनन्तरं तत् निराकृतं खलु। सिद्धान्तः कः कृतः? त्वकत्पितृकः मकत्पितृकः इत्येव रूपे इति खलु उक्तं। तदा बहुव्रीहिः सर्वनामसंज्ञो न भवति इत्येव अर्थः। बहुव्रीहौ यत् बहुव्रीहौ चिकीर्षिते यद्वाक्यं तत्र निषेधः न तत्र भवत्येव इति उक्तं खलु। अतः सूत्रं प्रत्याख्यातं। बहुव्रीहिः सर्वनामसंज्ञो न भवति इत्युक्ते उपसर्जनत्वादेव न भवति, सूत्रं नावश्यकमिति निराकृतम्। अस्तु, प्रकृतमनुसरामः। तृतीयासमासे सर्वनामसंज्ञा न भवति। तृतीयासमासः कः? तृतीयासमासः कः? तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृशसमूनार्थकलहनिपुणमिश्रश्लक्ष्णैः कर्तकरणे कृता बहुलम् इति सूत्रैः तृतीयासमासः खलु विधीयते। कर्तेरधिक इति अन्यान्यपि सूत्राणि सन्ति। किन्तु इह तृतीयासमासे इत्यनेन किं स्वीक्रियते? प्रतिपदोक्तसमासः स्वीक्रियते। प्रतिपदोक्तसमासः इत्युक्ते इदं सूत्रं किमर्थम् आरब्धम्? सर्वनामसंज्ञा निषेधार्थम् आरब्धं खलु। सर्वनामसंज्ञा प्राप्तिर्वक्तव्या। सर्वनामसंज्ञा प्राप्तिश्च सर्वादिशब्दानामेव भवति। सर्वादीनि सन्ति चेत्, सर्वादिशब्दः अस्ति चेत् तदा खलु सर्वनामसंज्ञा प्राप्ता, तदा खलु निषेधः। तर्हि तृतीया इति पदेन, तृतीया इति पदे प्रतिपदोक्तं न। यस्य सर्वनामसंज्ञा निषेधो वक्तव्यः तत्पदम् उच्चार्य यत्र समासो विहितः सः समासः ग्राह्यः। सर्वनामसंज्ञा प्राप्तिः वक्तव्या, प्राप्तिश्च सर्वादेरेव, तस्यैव निषेधो वक्तव्यः। यस्य सर्वनामसंज्ञा निषेधः कर्तव्यः अस्ति तत्पदम् उच्चार्य यः तृतीयासमासः विहितः सः ग्राह्यः। कः सः? पूर्वसदृशसमूनार्थ। अत एव एतदुदाहरणं। पूर्व इति शब्दः अस्ति खलु तत्र। अन्येपि सन्ति वा इति पश्यतु। एकमेव न, अन्यदपि भवति। मासः शब्दः तृतीयान्तं यत्किमपि भवितुमर्हति खलु। तृतीयान्तं यत्किमपि भवितुमर्हति। अस्तु, अतः तत्र सर्वनामसंज्ञा न भवति इति प्रतिपदोक्तत्वम्। अतः प्रथमसूत्रं यदस्ति, किं तत् सूत्रं? तत्कृतार्थे, यद्यपि तृतीया इति तत्र साक्षात् पठ्यते, परन्तु तत्र प्रतिपदोक्तत्वं नेष्टं। यस्य सर्वनामसंज्ञा निषेधो वक्तव्यः तस्य सर्वादेः, तस्य प्रतिपदोक्तत्वं विवक्षितम्। अतः प्रथमसूत्रेण यत्र समासः तत्र निषेधो नास्ति। शङ्कुलाखण्डः इति खलु अस्ति, तत्र मासेन कृतः पूर्वः, मासपूर्वः इत्यस्ति एकम् उदाहरणं। तत्र तु निषेधो नास्ति। शङ्कुलया कृतः खण्डः, शङ्कुलाखण्डः इति खलु अस्ति। तद्वत् मासेन कृतः पूर्वः इत्यस्ति चेत् तत्रापि मासपूर्वः इति भवति। तृतीया तत्कृतार्थेन गुणवचनेन इति सूत्रेण समासः भवति। तत्र निषेधो नास्ति, तत्र भवत्येव सर्वनामसंज्ञा भवत्येव। अतः पूर्वसदृशसमूनार्थ इति सूत्रेण यदि तृतीया समासः तत्रैव निषेधः।
सर्वनामसंज्ञा निषेधः साक्षादुच्चरितं प्रतिपदोक्तं नाम साक्षादुच्चरितं सूत्रे साक्षात् तत्पदम् उच्चार्य समासः यदि विधीयते सः समासः ग्राह्यः तदेव मया एतावत्पर्यन्तम् उपपादितं सर्वादिशब्दः यदि यत्र सूत्रे साक्षात् पठितः अस्ति तृतीयासमासविधायके तेन सूत्रेण प्राप्तसमासे एव सर्वनामसंज्ञा निषेधः इह पूर्वसदृश इति विहितः समासो गृह्यते प्रतिपदोक्तत्वात् न तु कर्तृकरणे कृता इति तेन त्वयका कृतम् इत्यत्र निषेधो न यस्य समासस्य सर्वनामसंज्ञा निषेधः उक्तः तस्य यद्वाक्यं तत्रैव खलु निषेधः यथा इदानीं मासेन पूर्वः मासपूर्वः इत्युक्तं तस्मै मासपूर्वाय तस्य यद्वाक्यं तत्समानार्थकं यद्वाक्यं मासेन पूर्वः तस्मै मासेन पूर्वाय तत्रैव निषेधः त्वया कृतम् इत्यस्ति समासरूपं किं भवति त्वया कृतम् इत्यत्र न रूपं किं समासरूपं किं भवति त्वत्कृतं त्वया कृतं त्वत्कृतं तस्य एकं वाक्यं वर्तते तस्य वाक्यं किं भवति त्वया कृतं तत्र वाक्ये सर्वनामसंज्ञा निषेधो नास्ति अन्यथा त्वयका कृतम् इति न सिद्ध्येत् त्वयका कृतं त्वयका कृतम् इत्यत्र युष्मच्छब्दः वर्तते सर्वनामसंज्ञकः तस्य अकच् प्रत्ययो भवति खलु तत्र निषेधो नास्ति इत्यतः अतः त्वयका कृतम् इति सिद्ध्यति तस्मात् यस्य समासस्य सर्वनामसंज्ञा निषेधः उक्तः तदीयं वाक्यमेव तत्समानार्थकं वाक्यमेव अत्र निषेधे ग्राह्यम् इति कृत्वा त्वयका कृतम् इति सिद्ध्यते तस्य सर्वनामता अस्त्येव अतः अकच् भवति तेन त्वयका कृतम् इत्यत्र निषेधो न ततः परं द्वन्द्वे च इति सूत्रम् द्वन्द्वे उक्तसंज्ञा नास्ति इति एतावता विरन्तुमिच्छामि गम्यते रत्नं श्वः कथयिष्यामि कश्चन क्लेशो वर्तते